इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः जतिन शर्मा। आदौ मुख्यवार्ताः। न्यूजीलैण्ड देशस्य प्रधानमन्त्री क्रिस्टोफर लक्सन इत्येषः अद्य 5 दिवसात्मिकायै भारतयात्रायै नवदिल्लीं सम्प्राप्तः। सहैव लक्सन दशमस्य रायसीना संवादस्यापि उद्घाटनसत्रे मुख्यातिथित्वेन भागं भजिष्यति। केन्द्रीय मन्त्री श्री अश्विनी वैष्णवः उक्तवान् यत् भारतं शीघ्रमेव हाइपरलूप परिवहनार्थं सज्जी भविष्यति, यतो हि सम्प्रति विकासाधीनायाः प्रौद्योगिक्याः अद्यावधि कृतेषु परीक्षणेषु आशाजनकः परिणामः सम्प्राप्तः। अन्तरिक्षे अवरुद्धयोः सुनीता विलियम्स बुच विल्मोर इत्यनयोः प्रत्यानयनाय स्पेस एक्स क्रू दशमाभियानस्य अन्तरिक्षयात्रिभिः सफल डॉकिंग प्रक्रिया सम्पाद्य अन्ताराष्ट्रिय अन्तरिक्षस्थानके प्रवेशो विहितः। बलूचिस्तान प्रान्तस्य नोश्की इत्यत्र बलोच मुक्तिसेनया प्रचण्ड गोलिका प्रहारेण न्यूनातिन्यूनं 12 पाकिस्तानी सैनिकाः मारिताः। प्रसारभारती देशे सर्वत्र हॉकी क्रीडायाः प्रसार प्रचारार्थं हॉकी इंडिया जमनलाल शर्मा पुरस्कारेण सम्मानिता। अपि च उड़िया साहित्यकारः रमाकान्त रथमहोदयः अद्य प्रातः भुवनेश्वरे 91तमे वयसि दिवङ्गतः। अथ वार्ताः विशदीकृत्य। न्यूजीलैण्ड देशस्य प्रधानमन्त्री क्रिस्टोफर लक्सन इत्येषः अद्य 5 दिवसात्मिकायै भारतयात्रायै नवदिल्लीं सम्प्राप्तः। तेन सह उच्चस्तरीय प्रतिनिधिमण्डलमपि समागतम्। मण्डलेऽस्मिन् मन्त्रिणः, वरिष्ठाधिकारिणः, व्यापारिणः, वार्ताहराः सहैव भारतीय प्रवासी समुदायस्य सदस्याः सन्ति। विदेश मन्त्रालयेन स्वीय वक्तव्यमाध्यमेन विज्ञापितं यत् प्रधानमन्त्री नरेन्द्र मोदी श्वः नवदिल्ल्यां न्यूजीलैण्ड देशस्य प्रधानमन्त्रिणा क्रिस्टोफर लक्सन इत्यमुना सह 25-द्विसहस्रतमस्य रायसीना संवादस्य उद्घाटनं विधास्यति। रायसीना संवादस्य दशमं संस्करणं श्वः आरभ्य मार्च मासस्य 29 दिनाङ्कं यावत् प्रचलिष्यति। श्रीमोदी न्यूजीलैण्ड देशस्य स्वीय समकक्षेण सह भारत न्यूजीलैण्ड देशयोः विभिन्न पक्षानाश्रित्य चर्चां साधयिष्यति। श्रीलक्सन दशमस्य रायसीना संवादस्य उद्घाटनसत्रे मुख्यातिथित्वेन भागं भजिष्यति। असौ राष्ट्रपति भवने राष्ट्रपतिना द्रौपदी मुर्मुः इत्यनया सहापि मेलिष्यति। केन्द्रीय रेल सूचना प्रसारण सूचना प्रौद्योगिकी मन्त्री श्री अश्विनी वैष्णवः उक्तवान् यत् IIT चेन्नई इत्यत्र 10,400 मीटरात्मिका दीर्घतमा हाइपरलूप परीक्षण नली एशियायाः दीर्घतमा हाइपरलूप परीक्षण सुविधा अस्ति, यद्धि शीघ्रमेव विश्वस्य दीर्घतमा परीक्षण सुविधा च भविष्यति। श्री वैष्णवः ह्यः एव IIT मद्रास डिस्कवरी परिसरे हाइपरलूप परीक्षण सुविधायाः भ्रमणकाले दृष्टस्य सजीव प्रदर्शनस्य दृश्य चलच्चित्रं सामाजिक माध्यमेषु प्रकाशयन् एतां सूचनां प्रदत्तवान्। सः विश्वासं प्रकटितवान् यत् भारतं शीघ्रमेव हाइपरलूप परिवहनार्थं सज्जी भविष्यति, यतो हि सम्प्रति विकासाधीनायाः प्रौद्योगिक्याः अद्यावधि कृतेषु परीक्षणेषु आशाजनकः परिणामः सम्प्राप्तः। Here at IIT Madras, one major experiment, one major project has been taken up by some of the young engineers and the professors for developing a new hyperloop. This is at this point of time experimental stage, but very good results are visible now. I congratulate the team of IIT Madras and Avishkar from Railways. We have been supporting this project for some time through funding as well as through technology. And today we have decided that the entire electronics of this thing, this project, will be developed in ICF Chennai. संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशेऽपि समुपलब्धो भविष्यति। अन्तरिक्षे अवरुद्धयोः सुनीता विलियम्स बुच विल्मोर इत्यनयोः प्रत्यानयनाय स्पेस एक्स क्रू दशमाभियानस्य अन्तरिक्षयात्रिभिः सफल डॉकिंग प्रक्रिया सम्पाद्य अन्ताराष्ट्रिय अन्तरिक्षस्थानके प्रवेशो विहितः। एतस्मिन् अभियाने चतुर्णाम् अन्तरिक्षयात्रिणां दलं प्रेषितमस्ति।
यत्र नासिकायाः एनी मैक्लेन निकोल एयर्स इत्येतौ जाक्सायाः अन्तरिक्षयात्री ताकुआ ओनिशी सहैव रोस्कोस्मोस इत्यस्य किरिल पेस्कोव इत्येते सन्ति। तेषामद्य एक्सपेडिशन 270 इत्यस्य चालकेन स्वागतमपि विहितम्। उडिया साहित्यस्य अतीव प्रथितः आधुनिकतावादी कविषु अन्यतमः समवाप्त पद्मभूषण पुरस्कारः रमाकान्त रथमहोदयः अद्य प्रातः भुवनेश्वरे 91तमे वयसि दिवंगतः। तस्य निधनेन सम्पूर्णमपि साहित्यजगत् शोकान्धकारेण व्यापृतमस्ति। 57 IAS अधिकारी रमाकान्त रथः ओडिशायाः मुख्य सचिवत्वेन सेवाकार्यम् अनुष्ठितवान्। सहैव केन्द्र सर्वकारस्यापि विविधेषु पदेषु कार्यरतः तेन स्वकीयं योगदानं प्रदत्तम्। तेन 98 वर्षादारभ्य 2000 वर्षं यावत् भारतीय साहित्याकादम्याम् अध्यक्षरूपेणापि कार्यं विहितम्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः प्रख्यात उडिया कवेः रमाकान्त रथस्य निधनमालक्ष्य दुःखं प्रकटितवती। स्वकीये सन्देशे राष्ट्रपतिना कथितं यत् रमाकान्त रथः भारतीय साहित्य जगतः कश्चन प्रमुखः व्यक्तिः आसीत्। राष्ट्रपतिना प्रोक्तं यत् प्रख्यात कविना उडिया साहित्ये अविस्मरणीय योगदानेन अखिल भारतीय साहित्यं समेधितम्। ओडिशायाः मुख्यमन्त्रिणा मोहन चरण माझी इत्यमुनापि रमाकान्त रथ महोदयस्य निधनमालक्ष्य स्वकीयः सन्तापः प्रकटीकृतः। तेन प्रख्यापितं यत् रमाकान्त महोदयेन राष्ट्रियान्ताराष्ट्रिय स्तरे ओडिशा साहित्यस्य गौरवं संवर्धितम्। केन्द्रीय मन्त्री धर्मेन्द्र प्रधानः जुएल ओराम सहैव अन्ये गणमान्याश्चापि रमाकान्त महोदयस्य निधनमालक्ष्य शोकं प्रकटितवन्तः। नवदिल्ल्याम् आयोजिते हॉकी इंडिया 7तम वार्षिक पुरस्कार 2024 इत्यस्मिन् स्वस्य अमूल्य योगदानस्य कृते प्रसार भारती हॉकी इंडिया जमनलाल शर्मा पुरस्कारेण सम्मानिता। एषः पुरस्कारः राष्ट्रे हॉकी क्रीडायाः प्रचार प्रसारणे प्रसार भारत्याः अमूल्य योगदानं प्रयासं च चिह्नीकरोति। समारोहेऽस्मिन् हॉकी इंडिया संस्थया हॉकी इंडिया मेजर ध्यानचंद आजीवन उपलब्धि पुरस्कारेण सहैव 50 लक्षरूप्यकाणां धनराशि पुरस्सरं 75,990 वर्षे विश्वचषकस्य विजयी दलस्य सदस्यानाम् अभिनन्दनं विहितम्। शीर्ष सम्मानितेषु सविता पुनिया हरमनप्रीत सिंहः च महिला पुरुष वर्गेषु 2024तम वर्षस्य उत्तम क्रीडकरूपेण हॉकी इंडिया बलबीर सिंह वरिष्ठ पुरस्कारेण सम्मानितौ। स्ववक्तव्ये प्रसार भारत्याः अध्यक्षः नवनीत सेहगलः उक्तवान् यत् देशे सर्वत्र हॉकी क्रीडायाः प्रचार प्रसारः प्रसार भारत्याः मुख्योद्देश्यं वर्तते। Prasar Bharati, we tried to make hockey reach every nook and corner of this country. And we at Prasar Bharati, through Doordarshan and our new OTT network that is Waves, we are trying to make hockey reach every nook and corner of the country to encourage not only the players, but also give them honor and respect that they deserve. केन्द्रीय गृह सहकारिता मन्त्री अमित शाहः असम राज्यस्य कोकराझार स्थलं सम्प्राप्तवान्। बोडो प्रादेशिक क्षेत्रे निवसद्भिः विविध सांस्कृतिक दलैः स्वीय सांस्कृतिक परम्परायाः प्रदर्शनपूर्वकं श्री शाहस्य स्वागतम् आचरितम्। श्री शाह मिजोरम यात्रानन्तरं गुवाहाटी स्थलस्य लोकप्रिय गोपीनाथ बोर्दोलोई अन्ताराष्ट्रिय विमानपत्तने अगच्छत्, यत्र असमस्य मुख्यमन्त्री डॉक्टर हिमन्त बिस्वा शर्मा अन्ये गणमान्याश्च तस्य स्वागतं कृतवन्तः। बलूचिस्तान प्रान्तस्य नोश्क इत्यत्र N40 इति राजमार्गे रक्षानिमिल क्षेत्रे फ्रंटियर कांस्टेबुलरी इति सैनिकान् वहन्तस्य बसयानस्य उपरि प्रचण्डगोलिका प्रहारेण न्यूनातिन्यूनं 12 पाकिस्तानी सैनिकाः मृताः, 26 व्रणिताश्च अभवन्। आक्रमणस्यानन्तरं चिकित्सालयेषु आपत्कालीन परिहाराः प्रचालिताः। FC मुख्यालयस्य अन्तर्बहिश्च एम्बुलेन्स यानानि च दृष्टानि। BLA इति बलोच मुक्तिसेनया पाकिस्तानी सेनायाः समूहोपरि घातक प्रहारस्य उत्तरदायित्वं स्वीकृत्य अद्यावधि न्यूनातिन्यूनं 90 सैन्यकर्मचारिणः मारिताः इति उद्घोषितम्। इति वार्ताः।